श्रीजगदम्बायै नमः। एकादशोऽध्यायः। नारद उवाच त्रिविधत्वं कथं च अस्य भस्मनः परिकीर्तितम् एतत् कथय मे देव महत्कौतूहलं मम। श्रीनारायण उवाच त्रिविधत्वं प्रवक्ष्यामि देवर्षे भस्मनः शृणु। महापापक्षयकरं महाकीर्तिकरं परं गोमयं योनिसम्बद्धं तद् हस्तेन एव गृह्यते। ब्राह्मैः मन्त्रैस्तु सन्दग्धं तत्शान्तिकृत् इह उच्यते। सावधानस्तु गृह्णीयात् नरः वै गोमयं तु यत् अन्तरिक्षे गृहीत्वा तत् षडङ्गेन दहेत्। अतः पौष्टिकं तत्समाख्यातं कामदं च ततः शृणु। प्रासादेन दहेत्येतत् कामदं भस्मकीर्तितं प्रातरुत्थाय देवर्षे भस्मव्रतपरः शुचिः। गवां गोष्ठेषु गत्वा तु नमस्कृत्य तु गोकुलं गवां वर्ण अनुरूपाणां गृह्णीयात् गोमयं शुभं। ब्राह्मणस्य च गौः श्वेता रक्ता गौः क्षत्रियस्य वा पीतवर्णा तु वैश्यस्य कृष्णा शूद्रस्य कथ्यते। पौर्णमास्याम् अमावास्याम् अष्टम्यां वा विशुद्धदीः प्रासादेन तु मन्त्रेण गृहीत्वा गोमयं शुभं। हृदयेन तु मन्त्रेण पिण्डीकृत्य तु गोमयं। रविरश्मि सुसंतप्तं शुचौ देशे मनोहरे तुषेन वा बुसैः वापि प्रासादेन तु निक्षिपेत्। अरणि उद्भवम् अग्निं वा श्रोत्रिय आघारजं तु वा तद् अग्नौ विन्यसेत्तं च शिवबीजेन मन्त्रतः गृह्णीयात्। अत तत्र अग्निकुण्डात् भस्म विचक्षणः नवपात्रं समादाय प्रासादेन तु निक्षिपेत्। केतकी पाटली तद्वत् उषीरं चन्दनं तथा नानासुगन्धिद्रव्याणि काश्मीरप्रभृतीनि च निक्षिपेत्। तत्र पात्रे तु सन्ध्यो मन्त्रेण शुद्धदीः जलस्नानं पुरा कृत्वा भस्मस्नानम् अतः परम्। जलस्नाने तु अशक्तः च भस्मस्नानं समाचरेत्। प्रक्षाल्य पादौ हस्तौ च शिरश्च ईशानमन्त्रतः समुद्धूल्य ततः पश्चात् आननं तत्पुरुषेण तु अघोरेण तु हृदयं नाभिं वामेन तत्परं सद्यो मन्त्रेण सर्वाङ्गं समुद्धूल्य विचक्षणः पूर्ववस्त्रं परित्यज्य शुद्धवस्त्रं परिगृहेत्। प्रक्षाल्य पादौ हस्तौ च पश्चात् आचमनं चरेत्। भस्मेन उद्धूलन अभावे त्रिपुण्ड्रं तु विधीयते। मध्याह्नात् प्राग् जलैः युक्तं परतः जलवर्जितं तर्जनी अनामिका मध्यैः त्रिपुण्ड्रं च समाचरेत्। मूर्ध्नि चैव ललाटे च कर्णे कण्ठे तथैव च हृदये चैव बाह्वोश्च न्यासस्थानं हि च उच्यते। पञ्च अङ्गुलैः न्यसेत् मूर्ध्नि प्रासादेन तु मन्त्रतः त्रयङ्गुलैः विन्यसेत् बाले शिरो मन्त्रेण देशिकः। सद्येन दक्षिणे कर्णे वामदेवेन वामतः अघोरेण तु कण्ठे च मध्याङ्गुल्या स्पृशेत् बुधः। हृदयं हृदयेन एव त्रिभिः अङ्गुलिभिः स्पृशेत्। विन्यसेत् दक्षिणे बाहौ शिखामन्त्रेण देशिकः। वामबाहौ न्यसेत् धीमान् कवचेन त्र्यङ्गुलैः। मध्येन संस्पृशेत् नाभ्याम् ईशान इति मन्त्रतः। ब्रह्म विष्णु महेशानाः तिस्रः रेखा इति स्मृताः। आद्यः ब्रह्मा ततो विष्णुः तद् ऊर्ध्वं तु महेश्वरः। एक अङ्गुलेन नमन्यस्तं यत् ईश्वरः तत्र देवता। शिरो मध्ये तु अयं ब्रह्मा ईश्वरः तु ललाटके। कर्णयोः अश्विनौ देवौ गणेशः तु गले तथा क्षत्रियश्च तथा वैश्यः शूद्रश्च उद्धूलनं त्यजेत्। सर्वेषाम् अन्त्यजातीनां मन्त्रेण रहितं भवेत्। अदीक्षितं मनुष्याणाम् अपि मन्त्रं विना भवेत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे त्रिविध भस्म माहात्म्य वर्णनं नाम एकादशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ द्वादशोऽध्यायः श्रीनारायण उवाच देवश्रे शृणु तत्सर्वं भस्म उद्दूलनजं फलं स रगस्यविधानं च सर्वकामफलप्रदं कपिलायाः शकृत्स्वच्छं गृहीत्वा गगने अपतत् न क्लिन्नं नापि कठिनं न दुर्गन्धं न च उषितम् उपरि अधः परित्यज्य गृह्णीयात् पतितं यदि पिण्डीकृत्य शिव अग्नि आधौ तच्छिपेत मूलमन्त्रितम् आधाय वाससा आच्छाद्य भस्माधाने विनिक्षिपेत सुकृते सुदृढे शुद्धे क्षालिते प्रोक्षिते शुभे विन्यस्य मन्त्री मन्त्रेण पात्रे भस्म विनिक्षिपेत् तैजसंधारवं च अथ मृण्मयं चैलमेव च अन्यद्वा शोभनं शुद्धं भस्म आधारं प्रकल्पयेत् क्षौमे चैव अतिशुद्धे वा धनवत् भस्म निक्षिपेत् प्रस्थितः भस्म गृह्णीयात् स्वयं च अनुचरो अपि वा न च अयुक्तकरे दद्यात् न च अशुचितले क्षिपेत् न संस्पृशेतो नीच अङ्गैः न क्षिपेत् न लङ्घयेत् तस्मात् वसितम् आदाय विनियुञ्जीत मन्त्रितं विभूतिधारणाविधिः स्मृतिप्रोक्तः मया ईरितः यदीय आचरणेन एव शिवतुल्यः न संशयः शैवैः सम्पादितं भस्म वैदिकैः शिवसन्निधौ भक्त्या परमया ग्राह्यं प्रार्थयित्वा तु पूजयेत् तन्त्रोक्तवर्त्मना सिद्धं भस्म तान्त्रिकपूजकैः यत्र कुत्रापि दत्तं चेत् तद्ग्राह्यं नैव वैदिकैः शूद्रैः कापालिकैः वा अथ पाखण्डैः अपरैस्तु तत् त्रिपुण्ड्रं धारयेत् भक्त्या मनसापि न लङ्घयेत् श्रुत्या विधीयते यस्मात् तत्यागी पतितः भवेत् त्रिपुण्ड्रधारणं भक्त्या तथा देह अवगुण्ठनं द्विजः कुर्यात् हि मन्त्रेण तत्यागी पतितः भवेत् उद्दूलनं त्रिपुण्ड्रं च भक्त्या नैव आचरन्ति ये तेषां नास्ति विनिर्मोक्षः संसारात् जन्मकोटिभिः येन भस्म उक्तमार्गेण धृतं न मुनिपुङ्गव तस्य विद्धि मुने जन्म निष्फलं सौकरं यथा येषां वपुः मनुष्याणां त्रिपुण्ड्रेण विना स्थितं श्मशानसदृशं तत् स्यात् न प्रेक्ष्यं पुण्यकृज्जनैः दिग्भस्मरहितं बालं दिग्ग्रामम् आशिवालयं दिग् अनीश अर्चनं जन्म दिग् विद्याम् अशिव आश्रयां त्रिपुण्ड्रं ये निन्दन्ति शिवमेव ते धारयन्ति च ये भक्त्या धारयन्ति तमेव ते यथा कृशानुरहितः भूधरः न विराजते अशेषसाधने अपि एवं भस्महीनं शिवार्चनम् उद्दूलनं त्रिपुण्ड्रं च श्रद्धया न आचरन्ति ये तैः पूर्व आचरितं सर्वं विपरीतं भवेदपि भस्मनावेदमन्त्रेण त्रिपुण्ड्रस्य च धारणं विना वेद उचित आचारं स्मार्तस्य अनर्थकारणं कृतं स्यात् अकृतं तेन श्रुतमपि अश्रुतं भवेत् अधीतम् अनधीतं च त्रिपुण्ड्रं यो न धारयेत् वृथा वेदाः वृथा यज्ञाः वृथा दानं वृथा तपः वृत उपसेवेन त्रिपुण्ड्रं यो न धारयेत् भस्मधारणकं त्यक्त्वा मुक्तिम् इच्छति यः पुमान् विश्वपानेन नित्यत्वं कुरुते हि आत्मनः हि सः स्रष्टा सृष्टिच्छलेन आह त्रिपुण्ड्रस्य च धारणं ससर्ज स ललाटं हि तिर्यग् ऊर्ध्वं न वर्तुलं तिर्यग्रेखाः प्रदृश्यन्ते ललाटे सर्वदेहिनां तथापि मानवाः मूर्खाः न कुर्वन्ति त्रिपुण्ड्रकं न तद्ध्यानं न तत् मोक्षं न तत् ज्ञानं न तत् तपः विना त्रिपुण्ड्रं च
विप्रेण यद् अनुष्ठितं वेदस्य अध्ययने शूद्रः न अधिकारी यथा भवेत् त्रिपुण्ड्रेण विना विप्रः न अधिकारी शिव अर्चने प्राङ्मुखः चरणौ हस्तौ प्रक्षाल्य आचम्य पूर्ववत् प्राणान् आयम्य संकल्प्य भस्मस्नानं समाचरेत् आधाय वसितं शुद्धम् अग्निहोत्री समुद्भवम् ईशानेन तु मन्त्रेण स्वमूर्ध्नि विनिक्षिपेत् तथ आदाय तद्भस्म मुखे च पुरुषेण तु अघोर आख्येन हृदये गुह्ये वामाह्वयेन च सद्यो जात अभिधानेन भस्म पादद्वये क्षिपेत् सर्व अङ्गं प्रणवेन एव मन्त्रेण उद्दूलनं ततः एतद् आग्नेयकं स्नानम् उदितं परमर्षिभिः सर्वकर्म समृद्ध्यर्थं कुर्याद् आदौ इदं बुधः ततः प्रक्षाल्य हस्तादीन् उपस्पृश्य यथाविधि त्रिपुण्ड्रं विधिना ललाटे हृदये गले पञ्चभिः ब्रह्मभिः वापि कृतेन वसितेन च धृतं एतत् त्रिपुण्ड्रं स्यात् सर्वकर्मसु पावनं शूद्रैः अन्त्यजहस्तस्थं न धार्यं भस्म च क्वचित् भस्मना स अग्निहोत्रेण लिप्तः कर्म समाचरेत् अन्यथा सर्वकर्माणि न फलन्ति कदाचन सत्यं शौचं जपः होमः तीर्थं देवादिपूजनम् तस्य व्यर्थम् इदं सर्वं यः त्रिपुण्ड्रकं न धारयेत् त्रिपुण्ड्रदृक् विप्रवरः यः रुद्राक्षधरः शुचिः स हन्ति रोगदुरितव्याधि दुर्भिक्ष तस्करान् सम् आप्नोति परं ब्रह्म यतः न आवर्तते पुनः स पङ्क्तिपावनः श्राद्धे पूज्यः विप्रैः सुरैरपि श्राद्धे यज्ञे जपे होमे वैश्वे देवे सुर अर्चने धृत त्रिपुण्ड्रः पूतात्मा मृत्युं जयति मानवः भस्मधारणमाहात्म्यं भूयो अपि कथयामि ते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् एकादशस्कन्धे भस्मधारणमाहात्म्यवर्णनं नाम 12ोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ 13ोऽध्यायः श्रीनारायण उवाच महापातकसङ्गाश्च पातक अन्यपराणि अपि नश्यन्ति मुनिशार्दूल सत्यं सत्यं न च अन्यथा एकं भस्म धृतं येन तस्य पुण्यफलं शृणु यतीनां ज्ञानदं प्रोक्तं वानस्थानां विरक्तिदं गृहस्थानां मुने तद्वत् धर्मवृद्धिकरं तथा ब्रह्मचर्य आश्रमस्थानां स्वाध्यायप्रदम् एव च शूद्राणां पुण्यदं नित्यम् अन्येषां पापनाशनं भस्मना उद्दूलनं चैव तथा तिर्यक् त्रिपुण्ड्रकं रक्षार्थं सर्वभूतानां विदत्ते वैदिकी श्रुतिः भस्मना उद्दूलनं चैव तथा तिर्यक् त्रिपुण्ड्रकं यज्ञत्वेन एव सर्वेषां विदत्ते वैदिकी श्रुतिः भस्मना उद्दूलनं चैव तथा तिर्यक् पुण्ड्रकं सर्वधर्मतया तेषां विदत्ते वैदिकी श्रुतिः भस्मना उद्दूलनं चैव तथा तिर्यक् पुण्ड्रकं माहेश्वराणां लिङ्गार्थं विदत्ते वैदिकी श्रुतिः भस्मना उद्दूलनं चैव तथा तिर्यक् पुण्ड्रकं विज्ञानार्थं च सर्वेषां विदत्ते वैदिकी श्रुतिः शिवेन विष्णुना चैव ब्रह्मणा वज्रिणा तथा हिरण्यगर्भेण तद् अवतारैः वरुणादिभिः देवताभिः धृतं भस्म त्रिपुण्ड्र उद्दूलनात्मकम् उमादेव्या च लक्ष्म्या च वाचा च अन्याभिः आस्तिकैः सर्वस्त्रीभिः धृतं भस्म त्रिपुण्ड्र उद्दूलनात्मना यच्च राक्षसगन्धर्व सिद्धविद्याधरादिभिः मुनिभिश्च धृतं भस्म त्रिपुण्ड्र उद्दूलन आत्मना ब्राह्मणैः क्षत्रियै वैश्यैः शूद्रैरपि च शङ्करैः उपभ्रंशैः धृतं भस्म त्रिपुण्ड्र उद्दूलनात्मना उद्दूलनं त्रिपुण्ड्रं च यैः सम् आचरितं मुदा ते एव शिष्टा विद्वांसः न इतरे मुनिपुङ्गव शिवलिङ्गं मणिः सख्यं मन्त्रः पञ्चाक्षरः तथा विभूतिः ओषधं पुंसां मुक्तिस्त्रीवश्य कर्मणि भुनक्ति यत्र भस्माङ्गः
मूर्खः वा पण्डितोऽपि वा तत्र भुङ्क्ते महादेवः स पत्नीकः वृषध्वजः भस्मच्छन्न सर्वाङ्गम् अनुगच्छति यः पुमान् सर्वपातकयुक्तोऽपि पूजितः मानवः अचिरात् भस्मच्छन्न सर्वाङ्गं यः स्तौति श्रद्धया सह सर्वपातकयुक्तोऽपि पूज्यते मानवः अचिरात् त्रिपुण्ड्रधारिणः भिक्षाप्रदानेन हि केवलं तेन अधीतं श्रुतं तेन सर्वम् अनुष्ठितं येन विप्रेण शिरसि त्रिपुण्ड्रं भस्मना कृतं कीकटेषु अपि देशेषु यत्र भूतिविभूषणः मानवस्तो वसेत् नित्यं काशीक्षेत्रसमं हि तत् दुःशीलः शीलयुक्तो वा योगयुक्तः अपि अलक्षणः भूतिशासनयुक्तः वा स पूज्यः मम पुत्रवत् छद्मना अपि चरेत् यः हि भूतिशासनम् ऐश्वर्यं सोऽपि यां गतिम् आप्नोति न तां यज्ञशतैरपि सम्पर्कात् लीलया वापि भयात् वा धारयेत्तु यः विधियुक्तः विभूतिं तु स च पूज्यः यथा हि अहं शिवस्य विष्णोः देवानां ब्रह्मणः तृप्तिकारणं पार्वत्याश्च महालक्ष्म्याः भारत्याः तृप्तिकारणं न दानेन न यज्ञेन न तपोभिः सुदुर्लभैः न तीर्थयात्रया पुण्यं त्रिपुण्ड्रेण च लभ्यते दानं यज्ञाश्च धर्माश्च तीर्थयात्राश्च नारद ध्यानं तपः त्रिपुण्ड्रस्य कलां न अर्हन्ति षोडशी यथा राजा स्वचिह्न अङ्कं स्वजनं मन्यते सदा तथा शिवः त्रिपुण्ड्र अङ्कं स्वकीयम् इव मन्यते द्विजातिः वा अन्यजातिः वा शुद्धचित्तेन भस्मना धारयेत्यः त्रिपुण्ड्र अङ्कं रुद्रः तेन वशीकृतः त्यक्तसर्वाश्रम आचारः लुप्तसर्वविक्रियो अपि सः सकृत् तिर्यक् त्रिपुण्ड्र अङ्कं धारयेत् सोऽपि मुच्यते न अस्य ज्ञानं परीक्षेत न कुलं न व्रतं तथा त्रिपुण्ड्र अंकितबालेन पूजयेव हि नारद शिवमन्त्रात् परः मन्त्रः नास्ति तुल्यं शिवात् परं शिवार्चनात् परं पुण्यं न हि तीर्थं सबस्मना रुद्राग्नेः यत्परं तीर्थं तद्भस्म परिकीर्तितं ध्वंसनं सर्वदुःखानां सर्वपापविशोधनम् अन्त्यजः वा अधमः वापि मूर्खः वा पण्डितोऽपि वा यस्मिन् देशे वसेत् नित्यं भूतिशासनसंयुतः तस्मिन् सदाशिवः सोमः सर्वभूतगणैः वृतः सर्वतीर्थैश्च संयुक्तः सान्निध्यं कुरुते सदा एतानि पवित्रितानि भस्मानि कामदहन अङ्गविभूषितानि त्रैपुण्ड्रकाणि रचितानि ललाटपट्टे लुम्पन्ति दैवलिखितानि दुरक्षराणि इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायाम् एकादशस्कन्धे त्रिपुण्ड्रधारणमाहात्म्यवर्णनं नाम त्रयोदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्दशोऽध्यायः। श्रीनारायण उवाच भस्मदिग्धशरीराय यः ददाति धनं मुदा तस्य सर्वाणि पापानि विनश्यन्ति न संशयः। श्रुतयः स्मृतयः सर्वाः पुराणानि अखिलान्यपि वदन्ति भूतिमाहात्म्यं तत्तस्मात् धारयेत् द्विजः सितेन भस्मना कुर्यात् त्रिसन्ध्यं यः त्रिपुण्ड्रकं सर्वपापविनिर्मुक्तः शिवलोके महीयते। योगी सर्वाङ्ककं स्नानम् आपादथलमस्तकं त्रिसन्ध्याम् आचरेत् नित्यम् आशु योगम् अवाप्नुयात्। भस्मस्नानेन पुरुषः कुलस्य उद्धारकः भवेत्। भस्मस्नानं जलस्नानात् असङ्ख्येय गुण अन्वितं सर्वतीर्थेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं लभते सर्वं भस्मस्नानात् न संशयः। महापातकयुक्तो वा युक्तः वापि उपपातकैः भस्मस्नानेन तत्सर्वं दहति अग्निरिव इन्धनं। भस्मस्नानात् परं स्नानं पवित्रं नैव विद्यते। एवमुक्तं शिवेन आदौ तदा स्नातः स्वयं शिवः तदा प्रभृति ब्रह्माद्याः मुनयश्च शिव अर्तिनः सर्वकर्मसु यत्नेन भस्मस्नानं प्रचक्रिरे। तस्मात् एतत् शिरस्नानम् आग्नेयं यः समाचरेत् अनेन एव शरीरेण स हि रुद्रः न संशयः। ये भस्मधारिणं दृष्ट्वा
परितृप्ताः भवन्ति ते देवासुरमुनीन्द्रैश्च पूज्याः नित्यं न संशयः। भस्मच्छन्न सर्वाङ्गं दृष्ट्वा उत्तिष्ठति यः पुमान् तं दृष्ट्वा देवराजः अपि दण्डवत् प्रणमिष्यति। अभक्ष्यभक्षणं येषां भस्मधारणपूर्वकं तेषां तद्भक्ष्यमेव स्यात् मुने न अत्र विचारणा। यः स्नाति भस्मना नित्यं जले स्नात्वा ततः परं ब्रह्मचारी गृहस्थो वा वानप्रस्थो अथवा आदरात् सर्वपापविनिर्मुक्तः स याति परमां गतिम्। आग्नेयं भस्मना स्नानं यतीनां च विशिष्यते। आर्द्रस्नानात् वरं भस्मस्नानम् आर्द्रवदः ध्रुवः। आर्द्रं तु प्रकृतिं विद्यात् प्रकृतिं बन्धनं विदुः। प्रकृतेस्तु प्रहाणाय भस्मना स्नानम् इष्यते। भस्मना सदृशं ब्रह्मन् न अस्ति लोकत्रयेषु अपि। रक्षार्थं मङ्गलार्थं च पवित्रार्थं पुरासुरैः भस्म दृष्ट्वा मुने पूर्वं दत्तं देव्यै प्रियेण तु। तस्मात् एतत् शिरस्नानम् आग्नेयं यः समाचरेत् भवपाशैः विनिर्मुक्तः शिवलोके महीयते। ज्वररक्षपिशाचश्च पूतना कुष्ठगुल्मकाः भगन्धराणि सर्वाणि च अशीतिवातरोगकाः 64 पित्तरोगाः श्लेष्माः 7 त्रिपञ्चकाः व्याघ्रक्षौरभयं चैव अपि अन्ये दुष्टग्रहाः अपि भस्मस्नानेन नश्यन्ति सिंहेन एव यथा गजाः। शुद्धशीतजलेन एव भस्मना च त्रिपुण्ड्रकं यो धारयेत् परं ब्रह्म स प्राप्नोति न संशयः। भस्मना च त्रिपुण्ड्रं च यः कोऽपि धारयेत् परं स ब्रह्मलोकमवाप्नोति मुक्तपापः न संशयः। यथा विधि ललाटे वै वह्निवीर्यप्रधारणात् नाशयेत् लिखितां यामी ललाटस्थां लिपिं ध्रुवं। कण्ठ उपरि कृतं पापं नाशयेत् तत्प्रधारणात् कण्ठे च धारणात् कण्ठभोगादिकृतपातकं। बाह्वोः बाहुकृतं पापं वक्षसा मनसा कृतं। नाभ्यां शिश्नकृतं पापं गुदकृतं पापं हरेत्। पार्श्वयोः धारणात् ब्रह्मन् परस्त्री आलिङ्गनादिकं तद्भस्मधारणं शस्तं सर्वत्र एव त्रिलिङ्गकं। ब्रह्मविष्णुमहेशानां त्रयग्नीनां च धारणं गुणलोकत्रयाणां च धारणं तेन वैकृतं। भस्मच्छन्नः द्विजः विद्वान् महापातकसम्भवैः दोषैः वियुज्यते सद्यः मुच्यते च न संशयः। भस्मनिष्ठस्य दह्यन्ते दोषाः भस्म अग्निसङ्गमात्। भस्मस्नानविशुद्धात्मा आत्मनिष्ठ इति स्मृतः। भस्मनादिग्ध सर्वाङ्गः भस्मदीप्त त्रिपुण्ड्रकः भस्मशायी च पुरुषः भस्मनिष्ठः इति स्मृतः। भूतप्रेतपिशाच आद्याः रोगाश्च अतीव दुस्सहाः भस्मनिष्ठस्य सान्निध्यात् विद्रवन्ति न संशयः। वासनात् भसितं प्रोक्तं भस्म कल्मषभक्षणात् भूतिकरी पुंसां रक्षाकरी पुरा। त्रिपुण्ड्रधारिणं दृष्ट्वा भूतप्रेतपुरःसराः भीता प्रकम्पिताः शीघ्रं नश्यन्ति एव न संशयः। स्मरणातेव रुद्रस्य यथा पापं प्रणश्यति अपि अकार्यसहस्राणि कृत्वा यः स्नाति भस्मना तत्सर्वं दहते भस्म यथा अग्निः तेजसा वनं कृत्वापि च अतुलं पापं मृत्युकालेऽपि यो द्विजः भस्मस्नायी भवेत् कश्चित् क्षिप्रं पापैः प्रमुच्यते। भस्मस्नानात् हि शुद्धात्मा जितक्रोधः जित इन्द्रियः मत्समीपं समागम्य न स भूयः अभिवर्तते। वनस्पतिगते सोमे भस्म उद्धूलितविग्रहः अर्चितं शङ्करं दृष्ट्वा सर्वपापै प्रमुच्यते। आयुष्कामः अथवा विद्वान् भूतिकामः अथवा नरः नित्यं वैधारयेद्भस्म मोक्षकामी च वैद्युजः। त्रिपुण्ड्रं परमं पुण्यं ब्रह्मविष्णुशिवात्मकं ये घोरा राक्षसाः प्रेताः ये च अन्ये
क्षुद्रजन्तवः त्रिपुण्ड्रधारणं दृष्ट्वा पलायन्ते न संशयः कृत्वा शौचादिकं कर्म स्नात्वा तु विमले जले भस्मना उद्दोलनं कार्यम् आपादतलमस्तकं केवलं वारुणं स्नानं देहे बाह्यमल अपहं विभूतिस्नानम् अनघं बाह्यान्तरमल अपहं त्यक्त्वा अपि वारुणं स्नानं तत्परः स्यात् न संशयः कृतमपि अकृतं सत्यं भस्मस्नानं विना मुने भस्मस्नानं श्रुतिप्रोक्तम् आग्नेयं स्नानमुच्यते अन्तर्बहिश्च संशुद्धं शिवपूजाफलं लभेत् यत् बाह्यमलमात्रस्य नाशकं स्नानमस्ति तत् तन्नाशयति तीव्रेण प्राणी बाह्यान्तरं मलं कृत्वापि कोटिशः नित्यं वारुणं स्नानमादरात् न भवति एव भूतात्मा भस्मस्नानं विना मुने यत् भस्मस्नानमाहात्म्यं तद्वेदः वेद तत्त्वतः यद्वा वेद महादेवः सर्वदेवशिखामणिः स्नानम् अकृत्वा एव यः कुर्यात् कर्म वैदिकं स तत्कर्म कला अर्धम् अपि न आप्नोति वस्तुतः यः करिष्यति यत्नेन भस्मस्नानं यथाविधि स एव एकः सर्वकर्मसु अधिकारी श्रुतः पावनं पावनानां च भस्मस्नानं श्रुतिश्रुतं न करिष्यति यः मोहात् स महापातकी भवेत् अनन्तैः वारुणैः स्नानैः यत्पुण्यं प्राप्यते द्विजैः ततो अनन्तगुणं पुण्यं भस्मस्नानात् अवाप्यते कालत्रयेऽपि कर्तव्यं भस्मस्नानं प्रयत्नतः भस्मस्नानं स्मृतं श्रौतं तत्यागी पतितः भवेत् मूत्रादि उत्सर्जन अन्ते तु भस्मस्नानं प्रयत्नतः कर्तव्यम् अन्यथा पूता न भविष्यन्ति मानवाः विधिवत्कृतशौचो अपि भस्मस्नानं विना द्विजः न भविष्यति पूतात्मा न अधिकारी अपि कर्मणि अपानवायुः निर्याते जिरुम्बणे स्कन्दने क्षुते श्लेष्म उद्गारे अपि कर्तव्यं भस्मस्नानं प्रयत्नतः श्रीभस्मस्नानमाहात्म्यस्य एकदेशः अत्र वर्णितः पुनश्च सम्प्रवक्ष्यामि भस्मस्नान उत्थितं फलं सावधानेन मनसा श्रोतव्यं मुनिपुङ्गव इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे विभूतिधारणमाहात्म्यवर्णनं नाम चतुर्दशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ पञ्चदशोऽध्यायः श्रीनारायण उवाच अग्निः इत्यादिभिः मन्त्रैः भस्म संशोध्य सादरं धारणीयं ललाटादौ त्रिपुण्ड्रं केवलं द्विजैः ब्रह्मक्षत्रियवैश्याश्च एते सर्वे द्विजाः स्मृताः तस्मात् द्विजैः प्रयत्नेन त्रिपुण्ड्रं धार्यम् अन्वहं यस्य उपनयनं ब्रह्मन् स एव द्विज उच्यते तस्मात् श्रौतं द्विजैः कार्यं त्रिपुण्ड्रस्य च धारणं विभूतिधारणं त्यक्त्वा यः सत्कर्म समाचरेत् तत्कृतं च अकृतप्रायं भवति एव न संशयः न गायत्री उपदेशो अपि भस्मनः धारणं विना ततो धृत्वा एव भस्म अङ्गे गायत्री जपमाचरेत् गायत्री मूलमेव आहुः ब्राह्मण्ये मुनिपुङ्गव सा भस्मधारण अभावे न केनापि उपदिश्यते न तावदधिकारः अस्ति गायत्री ग्रहणे मुने यावत् न भस्मबालादौ धृतम् अग्निसमुद्भवं भस्महीनललाटत्वं न ब्राह्मणाय अनुमापकम् एवमेव मया ब्रह्मन् हेतुः उक्तः सुपुण्यदः मन्त्रपूतं सितं भस्म ललाटे परिवर्तते स एव ब्राह्मणः विद्वान् सत्यं सत्यं मया उच्यते यस्य अस्ति सहजा प्रीतिः मणिवद् भस्मसङ्ग्रहे स एव ब्राह्मणः ब्रह्मन् सत्यं सत्यं मया उच्यते न यस्य सहजा प्रीतिः मणिवद् भस्मसङ्ग्रहे स चाण्डाल इति ज्ञेयः जन्म जन्मान्तरे ध्रुवं न यस्य सहजा प्रीतिः त्रिपुण्ड्र उद्दोलनादिषु स चाण्डाल इति ज्ञेयः
ज्ञेयः सत्यं सत्यं मया उच्यते। ये भस्मधारणं त्यक्त्वा भुञ्जन्ते च फलादिकं ते सर्वे नरकं घोरं प्राप्नुवन्ति न संशयः। विभूतिधारणं त्यक्त्वा यः शिवं पूजयिष्यति स दुर्भगः शिवद्वेष्टा स द्वेषः नरकप्रदः सर्वकर्मबहिः भूतः भस्मधारणवर्जितः। विभूतिधारणं त्यक्त्वा कुर्वन् हेमतुलामपि न तत्फलम् अवाप्नोति पतितः हि भवेत् हि सः। यथा उपवीतरहितैः सन्ध्या न क्रियते द्विजैः तथा सन्ध्या न कर्तव्या विभूतिरहितैः अपि। गत उपवीतैः सन्ध्यायां कार्यः प्रतिनिधिः क्वचित् जप आदिकं तु सावित्र्याः तथैव उपोष्णादिकं। विभूतिधारणे तु अन्यः नास्ति प्रतिनिधिः क्वचित्। विभूतिधारणं त्यक्त्वा यदि सन्ध्यां करोति यः प्रति अवैति एव येन असौ न अधिकारी तदा द्विजः। यथा श्रुत्वा अन्त्यजः वेदान् प्रत्यवैति तथा द्विजः प्रत्यवैति न सन्देहः। सन्ध्याकृत् भस्मवर्जितः सम्पादनीयं यत्नेन श्रौतं भस्म सदा द्विजैः स्मार्तं वा तदभावे तु लौकिकं वा समाहितैः यादृशं तादृशं वा अस्तु पवित्रं भस्मसन्ततं धारणीयं प्रयत्नेन द्विजैः सन्ध्यादिकर्मसु न संविशन्ति पापानि भस्मनिष्ठे ततः सदा। कर्तव्यम् अपि यत्नेन ब्राह्मणैः भस्मधारणं मध्य अङ्गुलित्रयेण एव स्वदक्षिणकरस्य तु षडङ्गुल आयतं मानम् अपि च अधिकं मानकं नेत्रयुग्मप्रमाणेन भाले दीप्तं त्रिपुण्ड्रकं कदाचित् भस्म न कुर्यात् स रुद्रः न अत्र संशयः। अकारः अनामिका प्रोक्तः उकारः मध्यमा अङ्गुलिः मकारः तर्जनी तस्मात् त्रिपुण्ड्रकं त्रिगुणात्मकं त्रिपुण्ड्रं मध्यमा तर्जनी अनामाभिः अनुलोमतः। अत्र ते कथयामि येनम् इतिहासं पुरातनं कदाचित् अत दुर्वासाः पितृलोकं गतः अभवत् भस्मसन्दिग्ध सर्वाङ्गः रुद्राक्ष आभरण अन्वितः शिव शङ्कर सर्वात्मन् श्रीमातः जगदम्बिके नामानि इति गृह्णन् उच्चैः तापसानां शिखामणिः कव्यवाड आदयः ते तु प्रत्युत्थान अभिवादनैः आसन आदि उपचारैश्च सम्मानं बहुचक्रिरे नानाकथाभिः अन्योन्यं सम्भाषान् चक्रिरे तदा। तस्मिंस्तु समये कुम्भीपाकस्थानं तु पापिनां घोरः सम् अभवत् शब्दः हा हताः स्म इति वादिनाम् मृथा स्म इति वदन्ति एके दग्धा स्म इति परे जगुः छिन्ना स्म विभिन्ना स्म इत्येवं रोदनकारिणः श्रुत्वा तं करुणं शब्दं दुःखितः मुनिराट् हृदि पप्रच्छ पितृनाथान् तान् केषां शब्दः अयम् इति अपि ते समूचुः मुने अत्र एव पुरी संयमनी पुरा वर्तते यमराट् अत्र पापिनां भोगदायकः नानादूतैः कालरूपैः कृष्णवर्णैः भयङ्करैः सहितः अत्र एव तत्पुर्यां नायकः विद्यते अनग तत्र कुण्डानि अनेकानि पापिनां भोगदानि च षडशीति घोररूपैः दूतैः परिवृतानि च तत्र मुख्यतमं कुण्डं कुम्भीपाक अभिदं महत् वर्तते तद्गतानां च यातनानां तु वर्णनं कर्तुं न शक्यते कैश्चित् अपि वर्षशतैरपि ये शिवद्रोहिणः सन्ति तदा देवी विनिन्दकाः ये विष्णुद्रोहिणः सन्ति पतन्ति अत्र एव ते मुने ये वेदनिन्दकाः सन्ति सूर्यस्य च गण ईशितुः ब्राह्मणानां द्रोहिणः ये पतन्ति अत्रैव ते मुने कामचाराश्च ये सन्ति तप्तमुद्राङ्कितश्च ये त्रिशूलधारिणः ये च पतन्ति अत्रैव ते मुने मातृ पितृ गुरु ज्येष्ठ
पुराणस्मृतिनिन्दकाः ये धर्मदूषकाः सन्ति पतन्ति अत्रैव ते मुने तेषामयं महाघोरः शब्दः श्रवणदारुणः श्रूयते अस्माभिः अनिशं वैराग्यं यश्रुतेः भवेत् इति तेषां वचः श्रुत्वा मुनिराट् तद्दिदृक्षया उत्थाय चलितः तूर्णं ययौ कुण्डसमीपतः अवाङ्मुखः ददर्श अधः तस्मिन् एव क्षणे मुने तत्रत्यानां पापिनां तु स्वर्गादिकम् अभूत् सुखम् हसन्ति केचित् गायन्ति नृत्यन्ति च तथा अपरे परस्परं रमन्ते ते अपि उन्मत्ताः सुखवर्धनात् मृदङ्गमुरजा वीणाडक्का दुन्दुभिनिस्वनाः समुद्भूतास्तु मधुराः पञ्चमस्वरभूषिताः वसन्तवल्ली पुष्पाणां सुगन्धमरुतः बभुः मुनिस्तु चकितः दृष्ट्वा यमदूताश्च विस्मिताः शीघ्रं ते कथयामासुः धर्मराजाय वेदिने महाराज महा आश्चर्यम् अधुना एव अभवत् विभो स्वर्गाद् अपि अधिकं सौख्यं कुम्भीपाकस्थापिनां निमित्तं नैव जानीमः कस्मात् इदम् अभूत् विभो चकिता स्म वयं सर्वे प्राप्ता देव त्वदन्तिकं निशम्य दूतवाणीं तां धर्मराट् शीघ्रमुत्थितः महामहिषमारूढः ययौ ते यत्र पापिनः तां वार्तां प्रेषयामास दूतद्वारा अमरावतीं श्रुत्वा तां देवराजो अपि प्राप्तः देवगणैः सह ब्रह्मलोकात् पद्मजः अपि वैकुण्ठात् विष्टरश्रवाः तत् लोकाच्च दिक्पालाः समाजग्मुः गणैः सह परिवार्य स्थिताः सर्वे कुम्भीपाकं मितस्ततः अपश्यन् तद्गतान् जीवान् स्वर्ग अधिकसुख अन्वितान् शकिताः एव ते सर्वे न विदुः तस्य कारणम् अहो पापस्य भोगार्थं कुण्डम् एतद्विनिर्मितं तत्र सौख्यं यदा जातं तदा पापात् किं भयम् उच्छिन्ना वेदमर्यादा परमेशकृता कथं भगवान् स्वस्य सङ्कल्पं विततं कृतवान् कथम् आश्चर्यमेतत् इत्येव भाषिणः तटस्थाः अभवन् सर्वे न विदुः तत्र कारणम् एतस्मिन् अन्तरे शौरिः सन्मन्त्रय विबुधादिभिः ययौ कश्चित् सुरगणैः सहितः शङ्कर आलयं पार्वत्या सहितं देवं कोडिकन्दर्पसुन्दरं रमणीयतम अङ्गं तं लावण्यखनिम् अद्भुतं सदा षोडशवर्षीयं नाना अलङ्कारभूषितं नानागणैः परिवृतं लालयन्तं परां शिवां ददर्श चन्द्रमौलिं स चतुर्वेदं ननामः वृत्तान्तं कथयामास चमत्कृतम् अतिस्फुटम् एतस्य कारणं देव न जानीमः कथञ्चन वद तत्कारणं देव सर्वज्ञो असि यतः प्रभो विष्णुवाक्यं तदा श्रुत्वा प्रसन्नमुखपङ्कजः उवाच मधुरं वाक्यं मेघगम्भीरया गिरा शृणु विष्णो तन्निमित्तं न आश्चर्यं तु अत्र विद्यते भस्मनः महिमा एव अयं भस्मना किं भवेत् न हि कुम्भीपाकं गतः द्रष्टुं दुर्वासा शैवसम्मतः अवाङ्मुखः ददर्श अधः तदा वायुवशात् हरे बालभस्मकणाः तत्र पतिता दैवयोगतः तेन जातम् इदं सर्वं भस्मनः महिमा तु अयम् इतः परं तु तत्तीर्थं पितृलोकनिवासिनां भविष्यति न सन्देहः यत्र स्नात्वा सुखी भवेत् पितृतीर्थं तु तन्नाम्ना अपि अथ ऊर्ध्वं भविष्यति मल्लिङ्गस्थापनं तत्र कार्यं देव्याश्च सप्तम पूजयिष्यन्ति ते तत्र पितृलोकनिवासिनः त्रैलोक्ये यानि तीर्थानि तत्र श्रेष्ठम् इदं भवेत् पितृईश्वरी पूजया तु त्रैलोक्यं पूजितं भवेत् श्रीनारायण उवाच इति देववचः श्रुत्वा देवं मूर्ध्ना प्रणम्य च तद् अनुज्ञां समादाय ययौ देवान्तिकं हरिः तत्सर्वं कथयामास कारणं शङ्कर उदितं साधु साधु इति ते प्रोचुः अमराः मौलिचालनैः शशंसुः भस्ममाहात्म्यं हरिब्रह्मादयः सुराः पितरश्चैव सन्तुष्टाः तीर्थलाभात् परन्तप तत्
तीर्थतीरे लिङ्गं च देव्या मूर्तिं यदाविधि स्थापयामासुः अमराः पूजयामासुः अन्वहं तत्र ये प्राणिनः अभूत् पापभोगार्थम् आस्थिताः ते विमानं समारुह्य गताः कैलासमण्डलं नाम्ना भद्रगणाः ते तु वसन्ति अद्यापि तत्र हि पुनश्च दूरदेशे तु कुम्भीपाकः विनिर्मितः निरुद्धं शैवगमनं दैवैः तत्र तु तद्दिनात् इति ते सर्वमाख्यातं भस्ममाहात्म्यमुत्तमं न अतः परतरं किञ्चित् अधिकं विद्यते मुने ऊर्ध्वपुण्ड्रविधिं चैव अपि अधिकारी विभेदतः प्रवक्ष्ये मुनिशार्दूल वैष्णव आगमलोकनाथ ऊर्ध्वपुण्ड्रप्रमाणानि दिव्यानि अङ्गुलिभेदतः वर्ण अभिमन्त्रदेवांश्च प्रवक्ष्यामि फलानि च पर्वत अग्रे नदीतीरे शिवक्षेत्रे विशेषतः सिन्धुतीरे च वाल्मीके तुलसीमूलम् आश्रिते मृद एताः तु सङ्ग्राह्य वर्जयेत् अन्यमृत्तिकाः श्यामं शान्तिकरं प्रोक्तं रक्तं वश्यकरं भवेत् श्रीकरं पीतम् इति आहुः धर्मदं श्वेतम् उच्यते अंगुष्ठः पुष्टिदः प्रोक्तः मध्यमा आयुष्करी भवेत् अनामिका आनन्दा नित्यं मुक्तिदा च प्रदेशिनी एतैः अङ्गुलिभेदैः तु कारयेत् न नखैः स्पृशेत् वर्ति दीप आवलिकृतिं वेणुपत्र आकृतिं तथा पद्मस्य मुकुल आकारं तथा कुर्यात् प्रयत्नतः मत्स्य कूर्म आकृतिं वापि शङ्ख आकारं ततः परम् दश अङ्गुलिप्रमाणं तु उत्तमोत्तमम् उच्यते नव अङ्गुलं मध्यमं स्यात् अष्टाङ्गुलम् अतः परं सप्त षट् पञ्चभिः पुण्ड्रं मध्यमं त्रिविधं स्मृतम् चतुः त्रिद्वय अङ्गुलैः पुण्ड्रं कनिष्ठं त्रिविधं भवेत् ललाटे केशवं विद्यात् नारायणम् अथ उदरे माधवं हृदि विन्यस्य गोविन्दं कण्ठकूपके उदरे दक्षिणे पार्श्वे विष्णुः इत्यभिधीयते तत्पार्श्वबाहुमध्ये च मधुसूदनमेव च त्रिविक्रमं कर्णदेशे वामकुक्षौ तु वामनं श्रीधरं बाहुके वामे हृषीकेशं तु कर्णके पृष्ठे च पद्मनाभं तु ककुद् दामोदरं स्मरेत् द्वादश एतानि नामानि वासुदेवेति मूर्धनि पूजाकाले च होमे च सायं प्रातः समाहितः नामानि उच्चार्य विधिना धारयेत् ऊर्ध्वपुण्ड्रकम् अशुचिः वापि अनाचारः मनसा पापम् आचरेत् शुचिः एव भवेत् नित्यं मूर्ध्नि पुण्ड्र अङ्गितः नरः ऊर्ध्वपुण्ड्रधरः मर्त्यः म्रियते यत्र कुत्रचित् स्वपाको अपि विमानस्थः मम लोके महीयते एकान्तिनः महाभागाः मत्स्वरूपविदः अमलाः स अन्तरालान् प्रकुर्वन्ति पुण्ड्रान् विष्णुपद आकृतीन् परम एकान्तिनो अपि एवं मत्पाद एकपरायणाः हरिद्राचूर्ण संयुक्तान् शूल आकारांस्तु अमलान् अन्ये तु वैष्णवाः पुण्ड्रान् अच्छिद्रान् अपि भक्तितः प्रकुर्वीरन् दीप पद्म वेणुपत्र उपमाकृतीन् अच्छिद्रानपि संच्छिद्रान् कुर्युः केवल वैष्णवाः अच्छिद्रकरणे तेषां प्रत्यवायो न विद्यते एकान्तिनां प्रपन्नानां परम एकान्तिनामपि अच्छिद्रपुण्ड्र आकरणे प्रत्यवायः महान् भवेत् ऊर्ध्वपुण्ड्रं तु यः कुर्यात् दण्ड आकारं तु शोभनं मध्ये छिद्रं वैष्णवाश्च नमो अन्तैः केशवादिभिः विमलानि ऊर्ध्वपुण्ड्राणि स अन्तराळानि यो नरः करोति विपुलं तत्र मन्दिरं मे करोति सः ऊर्ध्वपुण्ड्रस्य मध्ये तु विशाले सुमनोहरे लक्ष्म्या साकं सः आसीनः रमते विष्णुः अव्ययः निरन्तरालं यः कुर्याद् ऊर्ध्वपुण्ड्रं द्विज अधमः स हि तत्र स्थितं विष्णुं श्रियं चैव व्यपोहति
अच्छिद्रमूर्ध्वपुण्ड्रं तु यः करोति विमूढधीः स पर्यायेण तान्येति नरकान् 21। ऋजूनि स्फुटपार्श्वानि स अन्तरालानि विन्यसेत् ऊर्ध्वपुण्ड्राणि दण्ड अब्ज दीप मत्स्यनिभानि च शिखा उपवीतवत् धार्यम् ऊर्ध्वपुण्ड्रं द्विजेन च विना कृतः चेत् विफलाः क्रियाः सर्वा महामुने तस्मात् सर्वेषु कार्येषु कार्यं विप्रस्य धीमतः ऊर्ध्वपुण्ड्रं त्रिशूलं च वर्तुलं चतुरस्रकम् अर्धचन्द्र आदिकं लिङ्गं वेदनिष्ठः न धारयेत् जन्मना लब्धजातिस्तु वेदपन्थानमाश्रितः पुण्ड्र अन्तरं भ्रमात् वापि ललाटे नैव धारयेत् ख्यातिकानि आदिसिद्ध्यर्थं चापि विष्णु आगमादिषु स्थितं पुण्ड्र अन्तरं नैव धारयेत् वैदिकः जनः तिर्यक् त्रिपुण्ड्रं सन्त्यज्य श्रौतं कथमभिभ्रमात् ललाटे भस्मनात् तिर्यक् पुण्ड्रस्य त्रिपुण्ड्रस्य च धारणं विना पुण्ड्र अन्तरं मोहात् धारयन् नारकी भवेत् वेदमार्ग एकनिष्ठः तु मोहेन अपि अंकितः यदि पतति एव न सन्देहः तथा पुण्ड्र अन्तरादपि न अंकनं विग्रहे कुर्यात् वेदमार्गं समाश्रितः श्रौतधर्म एकनिष्ठानां लिङ्गं तु श्रौतमेव हि अश्रौतधर्मनिष्ठानाम् अश्रौतं लिङ्गमीदितं देवता वेदसिद्धायाः तासां लिङ्गं तु वैदिकम् अश्रौततन्त्रनिष्ठायाः तासाम् अश्रौतमेव च वेदसिद्धः महादेवः साक्षात् संसारमोचकः भक्तानामुपकाराय श्रौतं लिङ्गं ददाति च वेदसिद्धस्य विष्णोश्च श्रौतं लिङ्गं न च इतरत् प्रादुर्भावविशेषाणाम् अपि तस्य तदेव हि श्रौतं लिङ्गं तु विज्ञेयं त्रिपुण्ड्र उद्दोलनादिकम् अश्रौत ऊर्ध्वपुण्ड्रादि नैव तिर्यक् त्रिपुण्ड्रकं वेदमार्गैः मार्ग एकनिष्ठानां वेदोक्तेन एव वर्त्मना ललाटे भस्मनात् तिर्यक् त्रिपुण्ड्रं धारयम् एव हि यस्तु नारायणं देवं प्रपन्नः परमं पदम् धारयेत् सर्वदा शूलं ललाटे गन्धवारिणा इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे त्रिपुण्ड्र ऊर्ध्वपुण्ड्र धारणा विधिवर्णनं नाम पञ्चदशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षोडशोऽध्यायः। श्रीनारायण उवाच अथ श्रूयतां पुण्यं सन्ध्या उपासनमुत्तमं भस्मधारणमाहात्म्यं कथितं चैव विस्तरात् प्रातः सन्ध्याविधानं च कथयिष्यामि ते अनघ प्रातः सन्ध्यां स नक्षत्रां मध्याह्ने मध्यभास्करां स सूर्यां पश्चिमां सन्ध्यां तिस्रः सन्ध्या उपासते तद् भेदान् अपि वक्ष्यामि शृणु देवर्षि सप्तम उत्तमा तारक उपेता मध्यमा लुप्ततारका अधमा सूर्यसहिता प्रातः सन्ध्या त्रिधामता उत्तमा सूर्यसहिता मध्यमा अस्तमिते रवौ अधमा तारक उपेता सायं सन्ध्या त्रिधामता विप्रः वृक्षः मूलकानि अत्र सन्ध्या वेदशाखा धर्मकर्माणि पत्रं तस्मात् मूलं यत्नतः रक्षणीयं छिन्ने मूले नैव वृक्षः न शाखा सन्ध्या येन न विज्ञाता सन्ध्या येन न उपासिता जीवमानः भवेत् शूद्रः मृतः श्वा चैव जायते तस्मात् नित्यं प्रकर्तव्यं सन्ध्या उपासनमुत्तमं तदमावे अन्यकर्मादौ अधिकारी भवेत् न हि उदय अस्तमयात् ऊर्ध्वं यावत् स्यात् घटिकात्रयं तावत् सन्ध्याम् उपासीत प्रायश्चित्तं ततः परं काल अतिक्रमणे जाते चतुर्थ अर्घ्य प्रदापयेत् अथवा
अष्टशतं देवीं जप्त्वा आदौ तां समाचरेत्। यस्मिन् काले तु यत्कर्म तत्काल अधीश्वरीं च तां सन्ध्याम् उपास्य पश्चात्तु तत्कालीनं समाचरेत्। गृहे साधारणा प्रोक्ता, गोष्ठे वै मध्यमा भवेत्। नदीतीरे च उत्तमा स्यात्, देवी गृहे तत् उत्तमा। यथो देव्या उपासेयं ततो देव्यास्तु सन्निधौ सन्ध्यात्रयं प्रकर्तव्यं तद् अनन्त्याय कल्पते। एतस्य अपरं देवं ब्राह्मणानां च विद्यते। न विष्णु उपासना नित्या न शिव उपासना तथा। यदा भवेत् महादेव्याः गायत्र्याः श्रुतिचोदिता सर्ववेदसारभूता गायत्र्यास्तु समर्चना। ब्रह्मादयो अपि सन्ध्यायां तां ध्यायन्ति जपन्ति च। वेदा जपन्ति तां नित्यं वेद उपास्या ततः स्मृता। तस्मात् सर्वे द्विजाः शाक्ताः न शैवा न च वैष्णवाः आदिशक्तिम् उपासन्ते गायत्रीं वेदमातरम्। आचान्तः प्राणम् आयम्य केशवादिकनामभिः केशवश्च तथा नारायणः माधव एव च गोविन्दः विष्णुरेव अथ मधुसूदन एव च त्रिविक्रमः वामनश्च श्रीधरोऽपि ततः परं ऋषिकेशः पद्मनाभः दामोदर अतः परं सङ्कर्षणः वासुदेवः प्रद्युम्नो अपि अनिरुद्धकः पुरुषोत्तम अधोक्षजौ च नारसिंहः अच्युतस्तथा जनार्दन उपेन्द्रश्च हरिः कृष्णः अन्तिमः तथा। ओङ्कारपूर्वकं नाम चतुर्विंशतिसङ्ख्यया स्वाहा अन्तैः प्राशयेत् वारी नमो अन्तैः स्पर्शयेत् तथा केशवादित्रिभिः पीत्वा द्वाभ्यां प्रक्षालयेत् खरो मुखं प्रक्षालयेत् द्वाभ्याम् उन्मार्जनं तथा एकेन पाणिं सम्प्रोक्ष्य पादौ अपि शिरोऽपि च। सङ्कर्षणादिदेवानां 12 अङ्गानि संस्पृशेत्। दक्षिणेन उदकं पीत्वा वामेन संस्पृशेत् बुधः तावत् न शुद्ध्यते तोयं यावत् वामेन न स्पृशेत्। गोकर्ण हस्तेन माशमात्रं जलं पिबेत् ततो न्यून अधिकं पीत्वा सुरापायी भवेत् द्विजः। संहत अंगुलिना तोयं पाणिना दक्षिणेन तो मुक्त अंगुष्ठकनिष्ठाभ्यां शेषेन आचमनं विदुः। प्राणायामं ततः कृत्वा प्रणवस्मृतिपूर्वकं गायत्रीं शिरसा सार्धं तुरीयपदसंयुतां दक्षिणे रेचयेत् वायुं वामेन पूरित उदरं कुम्भेन धारयेत् नित्यं प्राणायामं विदुः। बुधाः पीडयेत् दक्षिणां नाडीम् अंगुष्ठेन तथा उत्तरां अनामिकाभ्यां तु मध्यमां तर्जनीं त्यजेत्। रेचकः पूरकश्चैव प्राणायामः अथ कुम्भकः प्रोच्यते सर्वशास्त्रेषु योगिभिः यतमानसैः। रेचकः सृजते वायुं पूरकः पूरयेत् तं साम्येन संस्थितिः यत्तत् कुम्भकः परिकीर्तितः नीलोत्पलदलश्यामं नाभिमध्ये प्रतिष्ठितं चतुर्भुजं महात्मानं पूरके चिन्तयेत् हरिं। कुम्भकेतो हृदि स्थाने ध्यायेतो कमलासनं प्रजापतिं जगन्नाथं चतुर्वक्त्रं पितामहं। रेचके शङ्करं ध्यायेत् ललाटस्थं महेश्वरं शुद्धस्फटिकसङ्काशं निर्मलं पापनाशनं। पूरके विष्णुसायुज्यं कुम्भके ब्रह्मणः गतिं। रेचकेन तृतीयं तो प्राप्नुयात् ईश्वरं परं पौराण आचमनाद्यं च प्रोक्तं देवर्षिसत्तम। श्रौतम् आचमन आद्यं च शृणु पाप अपहं मुने। प्रणवं पूर्वमुच्चार्य गायत्रीं तो तद् इति रुचं पादोदौ व्याकृतिः तिस्रः श्रौत आचमनमुच्यते। गायत्रीं शिरसा सार्धं जपेत् व्याकृतिपूर्विकां प्रतिप्रणवसंयुक्तां त्रितयं प्राणसंयमः। स लक्षणं तु प्राणानाम् आयामं कीर्त्यते अधुना। नानापाप एकशमनं महापुण्यफलप्रदं। 5 अङ्गुलीभिः नासाग्रं पीडयेत् प्रणवेन तु। सर्वपापहरा मुद्रा वानप्रस्थ ग्रहस्थयोः कनिष्ठ अनामिका अंगुष्ठैः यतेः च ब्रह्मचारिणः।
आपोहिष्ट इति तिसृभिः प्रोक्ष्णं स्यात् कुश उदकैः ऋगन्ते मार्जनं कुर्यात् पाद अन्ते च वा समाहितः नवप्रणवयुक्तेन आपोहिष्ट इति अनेन तु नश्येत अगं मार्जनेन संवत्सर समुद्भवं तथा आचमनं कृत्वा सूर्यश्च इति पिबेत् अपः अन्तःकरण संभिन्नं पापं तस्य विनश्यते प्रणवेन व्याकृतिभिः गायत्र्या प्रणव आद्यया अपोहिष्ट इति सूक्तेन मार्जनं चैव कारयेत् उद्धृत्य दक्षिणे हस्ते जलं गोकर्णवत् कृते नीत्वा तं नासिकाग्रं तु वामकुक्षौ स्मरेद् अगं पूरुषं कृष्णवर्णं च ऋतं च इति पठेत् ततः द्रुपदां वा रुचं पश्चात् दक्ष नासापुटेन च श्वासमार्गेण तं पापम् आनयेत् करवारिणि न अवलोक्य एव तद्वारि वामभागे अश्मनि क्षिपेत् निष्पापं तु शरीरं मे सञ्जातम् इति भावयेत् उत्थाय तु ततः पादौ द्वौ समौ सन्नियोजयेत् जल अञ्जलिं गृहीत्वा तु तर्जनी अङ्गुष्ठभर्जितं बीज्य भानुं क्षिपेत् वारि गायत्र्या च अभिमन्त्रितं त्रिवारं मुनिशार्दूल विधिः एषा अर्घ्यमोचने ततः प्रदक्षिणां कुर्यात् असौ आदित्यमन्त्रतः मध्याह्ने सकृदेव स्यात् सन्ध्ययोः तु त्रिवारतः ईषत् नम्रः प्रभाते तु मध्याह्ने दण्डवत्स्थितः आसने च उपविष्टः तु द्विजः सायं क्षिपेत् अपः उदकं प्रक्षिपेत् यस्मात् कारणम् अतः शृणु 30 कोट्यः महावीराः मन्देः नाम राक्षसाः कृतघ्ना दारुणा घोराः सूर्यमिच्छन्ति खादितुं ततो देवगणाः सर्वे ऋषयश्च तपोधनाः उपासते महासन्ध्यां प्रक्षिपन्ति उदक अञ्जलिं दह्यन्ते तेन दैत्याः ते वज्रीभूतेन वारिणा एतस्मात् कारणात् विप्राः सन्ध्यां नित्यम् उपासते महापुण्यस्य जननं सन्ध्योपासनम् ईरितम् अर्घ्य अङ्गभूतमन्त्रो अयं प्रोच्यते शृणु नारद यदुच्चारणमात्रेण स अङ्गं सन्ध्याफलं भवेत् स अहम् अर्को अस्मि अहं ज्योतिः आत्मा ज्योतिः अहं शिवः आत्मज्योतिः अहं शुक्लः सर्वज्योतिः रसो अस्मि अहम् आगच्छ वरदे देवी गायत्री ब्रह्मरूपिणी जप अनुष्ठान सिद्ध्यर्थं प्रविश्य हृदयं मम उत्तिष्ठ देवी गन्तव्यं पुनः आगमनाय च अर्घ्येषु देवी गन्तव्यं प्रविश्य हृदयं मम ततः शुद्धः स्थले नैजम् आसनं स्थापयेत् बुधः तत्र आरुह्य जपेत् पश्चात् गायत्रीं वेदमातरम् अत्रैव केचरी मुद्रा प्राणायाम उत्तरं मुने प्रातः सन्ध्या विधाने च कीर्तिता मुनिपुङ्गव तन्नाम अर्थं प्रवक्ष्यामि सादरं शृणु नारद चित्तं चरति के यस्मात् जिह्वा चरति के गता भुवोः अन्तर्गता दृष्टिः मुद्रा भवति केचरी न च आसनं सिद्धसमं च न कुम्भसदृशः अनिलः न केचरी समा मुद्रा सत्यं सत्यं च नारद घण्टावत् प्रणव उच्चारात् वायुं निर्जित्य यत्रतः स्थिर आसने स्थिरो भूत्वा निरहङ्कार निर्ममः लक्षणं नारद मुने शृणु सिद्धासनस्य च योनिस्थानकम् अङ्गुलिमूलघटितं कृत्वा दृढं विन्यसेत् मेढ्रे पादम् अथ एकमेव हृदयं कृत्वा समं विग्रहं स्थाणुः संयमित इन्द्रियः अचल दृशा पश्यन् भ्रुवोरन्तरं तिष्ठति एतद् अतीव योगी सुखदं सिद्धासनं प्रोच्यते आयातु वरदा देवी अक्षरं ब्रह्मसंहितं गायत्री छन्दसा मातः इदं ब्रह्म जुषस्व मे यद् अह्ना कुरुते पापं तद् अह्नात् प्रतिमुच्यते यद् रात्र्या कुरुते पापं तद् रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवी संध्या विद्ये सरस्वती अजरे अमरे देवी सर्वदेवी नमोस्तुते तेजो असि इति इत्यादि मंत्रेण देवीम् आवाहयेत् ततः यत्कृतं त्वद् अनुष्ठानं तत्सर्वं पूर्णमस्तु मे ततः शाप विमोक्षाय विधानं सम्यगाचरेत् ब्रह्मशापः ततो विश्वामित्रस्य च तथैव च
वसिष्ठशापः इत्येतत् त्रिविधं शापलक्षणं ब्रह्मणस्मरणेन एव ब्रह्मशापः निवर्तते। विश्वामित्रस्मरणतः विश्वामित्रस्य शापतः वसिष्ठस्मरणादेव तस्य शापः विनश्यति। कृत्पद्ममध्ये पुरुषं पुरप्रमाणं सत्यात्मकं सर्वजगत्स्वरूपं ध्यायामि नित्यं परमात्मसंज्ञं चिद्रूपमेकं वचसाम् अगम्यम्। अथ न्यासविधिं वक्ष्ये। सन्ध्यायाः अङ्गसम्भवम् ओङ्कारं पूर्ववत् योज्यं ततो मन्त्रान् उदीरयेत्। भूः इति उक्त्वा च पादाभ्यां नमः इत्येव च उच्चरेत्। भुवः पूर्वं तु जानुभ्यां स्वः कटिभ्यां नमो वदेत्। महर्नाभ्यै जनश्चैव हृदयाय ततः तपः कण्ठाय च ततः सत्यं ललाटे परिकीर्तयेत्। अङ्गुष्ठाभ्यां तत्सवितुः तर्जनीभ्यां वरेण्यकम् भर्गोदेवस्य मध्यमाभ्यां धीमहि इत्येव कीर्तयेत्। अनामाभ्यां कनिष्ठाभ्यां धियो यो नः पदं वदेत्। प्रचोदयात् करपृष्ठतलयोः विन्यसे सुधीः। ब्रह्मात्मने तत्सवितुः हृदयाय नमः तथा विष्णवात्मने वरेण्यं च शिरसे नमः इत्यपि। भर्गोदेवस्य रुद्रात्मने शिखायै प्रकीर्तितं। शक्त्यात्मने धीमहि इति कवचाय। ततः परं कालात्मने धियो यो नः नेत्रत्रय उदीरितं। प्रचोदयाच्च सर्वात्मने अस्त्राय परिकीर्तितम्। अक्षरन्यासम् एव अग्रे कथयामि महामुने। गायत्रीवर्णसम्भूत न्यासः पापहरः परः। प्रणवं पूर्वमुच्चार्य वर्णन्यासः प्रकीर्तितः। तत्कारम् आदौ उच्चार्य पाद अङ्गुष्ठद्वयेन सेत्। सकारं गुल्फयोः तत् विकारं जङ्घयोः न्यसेत्। जान्वोः तुकारं विन्यस्य ऊर्वोश्चैव वकारकं रेखारं च गुदेनस्य निकारं लिङ्ग एव च। कठ्यां यकारमेव अत्र बकारं नाभिमण्डले। गोकारं हृदयेनस्य देकारं स्तनयोः द्वयोः वकारं हृदि विन्यस्य स्यकारं कण्ठकूपके। धीकारं मुखदेशे तु मकारं ताळुदेशके। हिकारं नासिकाग्रे तु दिकारं नेत्रमण्डले। भ्रूमध्ये चैव योकारं च ललाटके। नकारं वै पूर्वमुखे प्रकारं दक्षिणे मुखे। चोकारं पश्चिममुखे दकारं च उत्तरे मुखे। याकारं मूर्ध्नि विन्यस्य ठकारं व्यापकं न्यसेत्। एतत् न्यासविधिं केचित् न इच्छन्ति जपतत्पराः। ततो ध्यायेत् महादेवीं जगन्मातरमम्बिकां। भास्वत् जपाप्रसूनाभां कुमारीं परमेश्वरीं रक्ताम्बुज आसन आरूढ्यां रक्तगन्धानुलेपनां रक्तमाल्याम्बरधरां चतुरास्यां चतुर्भुजां त्रिनेत्रां सृक्स्रुवौ मालां कुण्डिकां चैव बिभ्रतीं सर्वाभरणसन्दीप्तां ऋग्वेद अध्यायिनीं परां हंसपत्राम् आवहनीय मध्यस्थां ब्रह्मदेवतां चतुष्पदाम् अष्टकुक्षिं सप्तशीर्षां महेश्वरीं अग्निवक्त्रां रुद्रशिखां विष्णुचित्तां तु भावयेत्। ब्रह्मा तु कवचं यस्याः गोत्रं साङ्ख्यायनं स्मृतम्। आदित्यमण्डल अन्तस्तां ध्याये देवी महेश्वरीं। एवं ध्यात्वा विधानेन गायत्रीं वेदमातरं ततो मुद्रा प्रकुर्वीत देव्याः प्रीतिकरा शुभाः। सुमुखं सम्पुटं चैव विततं विस्तृतं तथा द्विमुखं त्रिमुखं चैव चतुष्कं पञ्चकं तथा षण्मुख अधोमुखं चैव व्यापक अञ्जलिकं तथा शकटं यमपाशं च ग्रन्थिं सम्मुखोन्मखं
शकटं यमपाशं च ग्रथितं सम्मुख उन्मुखं विलम्बं मुष्टिकं चैव मत्स्यं कूर्मं वराहकं सिंहक्रान्तं महाक्रान्तं मुद्गरं पल्लवं तथा 24 मुद्राश्च गायत्र्याः सम्प्रदर्शयेत् शताक्षरं च गायत्रीं सकृद् आवर्तयेत् सुधीः 24 अक्षराणि गायत्र्याः कीर्तितानि हि जातवेदसनाम्नीं च रुचम् उच्चारयेत् ततः त्रयम्बकस्य रुचम् आवृत्य गायत्री शतवर्णका भवति इयं महापुण्या सकृज्जप्या बुधैः इयम् ओङ्कारं पूर्वमुच्चार्य भूः भुवः स्वः तथैव च 24 अक्षरां च गायत्रीं उच्चरेत् ततः एवं नित्यं जपं कुर्यात् ब्राह्मणः विप्रपुङ्गवः स समग्रं फलं प्राप्य सन्ध्यायाः सुखम् एदते इति श्रीमद्देवी भागवते महापुराणे 18 संहितायाम् 11 स्कन्धे सन्ध्या उपासननिरूपणं नाम 16 सर्वं जगदम्बार्पणमस्तु। अथ 17 श्रीनारायण उवाच भिन्नपादा तु गायत्री ब्रह्महत्या प्रणाशिनी अभिन्नपादा गायत्री ब्रह्महत्यां प्रयच्छति अच्छिद्यपादा गायत्री जपं कुर्वन्ति ये द्विजाः अधोमुखाश्च तिष्ठन्ति कल्पकोटिशतानि च सम्पुटा एका षडोङ्कारा गायत्री विविधामथा धर्मशास्त्रपुराणेषु इतिहासेषु सुव्रत पञ्चप्रणवसंयुक्तां जपेद् इति अनुशासनं जप संख्या 8 भाग अन्ते पादः जप्यः तुरीयकः सह द्विजः परमो ज्ञेयः परं सायुज्यम् आप्नुयात् अन्यथा प्रजपेत् यः तु स जपः विफलः भवेत् सम्पुटा एका षडोङ्कारा भवेत् स ऊर्ध्वरेतसां गृहस्थः ब्रह्मचारी वा मोक्षार्थीं तुरीयां जपेत् तुरीयपादः गायत्र्याः परो रजसे सावधो ध्यानम् अस्य प्रवक्ष्यामि जप स अङ्गफलप्रदं हृदि विकसितपद्मं स अर्कसोम अग्निबिम्बं प्रणवमयम् अचिन्त्यं यस्य पीठं प्रकल्प्यम् अचल परमसूक्ष्मं ज्योतिराकाशसारं भवतु मम मुदे असौ सच्चिदानन्दरूपः त्रिशूलयोनि सुरभिम् अक्षमालां च लिङ्गकम् अम्बुजं च महामुद्राम् इति 7 प्रदर्शयेत् सा सन्ध्या सा एव गायत्री सच्चिदानन्दरूपिणी भक्त्या तां ब्राह्मणः नित्यं पूजयेत् च नमेत् ततः ध्यातस्य पूजां कुर्वीत पञ्चभिः च उपचारकैः लं प्रत्यात्मने गन्धम् अर्पयामि नमो नमः हम् आकाशात्मने पुष्पं च अर्पयामि नमो नमः यं च वायुवात्मने धूपं च अर्पयामि ततो वदेत् रं च वन्यात्मने दीपमर्पयामि ततो वदेत् वं अमृतात्मने तस्मै नैवेद्यम् अपि च अर्पयेत् यं रं लं वं हम् इति च पुष्पाञ्जलिम् अथ अर्पयेत् एवं पूजां विधाय अथ च अन्ते मुद्राः प्रदर्शयेत् ध्यायेतो मनसा देवी मन्त्रमुच्चारयेत् शनैः न कम्प्यः चिरः ग्रीवां दन्तान् न एव प्रकाशयेत् विधिना 28 एव वा 10 वारम् अशक्तः वा न अतः न्यूनं कदाचन तथा उद्वासयेत् देवी उत्तम इति अनुवाकतः न गायत्रीं जपेत् विद्वान् जलमध्ये कथञ्चन यतः स अग्निमुखी प्रोक्तः इत्याहुः केचित् महर्षयः सुरभि ज्ञानशूर्पं च कूर्मः योनिश्च पङ्कजं लिङ्गं निर्वाणकं चैव जप अन्ते 8 प्रदर्शयेत् यदक्षरपदभ्रष्टं स्वरव्यञ्जनवर्जितं तत्सर्वं क्षम्यतां देवी कश्यप प्रियवादिनी गायत्री तर्पणं च अतः करणीयं महामुने गायत्री छन्द आख्यातं विश्वामित्र ऋषिः स्मृतः सविता देवता प्रोक्ता विनियोगश्च तर्पणे भूः इति उक्त्वा च ऋग्वेदपुरुषं तर्पयामि च भुवः इत्येतदुक्त्वा च यजुर्वेदमतो वदेत् स्वः व्याहृतिं सम्मुक्त्वा च सामवेदं समुच्चरेत् मह इत्येतदुक्त्वा अन्ते अथर्ववेदं च तर्पयेत् जनपदान्ते इतिहास पुराणम् इति ईरयेत्
तप सर्वागमं चैव पुरुषं तर्पयामि च सत्यं च सत्यलोक आख्यपुरुषं तर्पयामि च ॐ भूः भुवः लोकपुरुषं तर्पयामि ततो वदेत् स्वः स्वर्गलोकपुरुषं तर्पयामि ततः परम् ॐ भूः एकपदां नाम गायत्रीं तर्पयामि च भुवः द्विपदां गायत्रीं तर्पयामि इति कीर्तयेत् स्वश्च त्रिपदां गायत्रीं तर्पयामि ततो वदेत् ॐ भूर्भुवः स्वहश्च इति तथा गायत्रीं च चतुष्पदाम् उषसीं चैव गायत्रीं सावित्रीं च सरस्वतीं वेदानां मातरं पृथ्वीम् अजां चैव तु कौशिकीं सांकृतिं वै सार्वजितिं गायत्रीं तर्पणे वदेत् तर्पण अन्ते च शान्त्यर्थं जातवेदसं ईरयेत् मानस्तोक इति मन्त्रं च शान्त्यर्थं प्रजपेत् सुधीः ततो अपि त्रयम्बकः मन्त्रः शान्त्यर्थः परिकीर्तितः तत्क्षम्यः इति तत्क्षम्योः इति मन्त्रं च जपेत् शान्त्यर्थमेव तु अथो देवा इति द्वाभ्यां सर्वाङ्गस्पर्शनं चरेत् स्योन पृथिवी मन्त्रेण भूम्यै कुर्यात् प्रणामकं यथाविधि च गोत्रादीन् उच्चरेत् द्विजसत्तमः एवं विधानं सन्ध्यायाः प्रातःकाले प्रकीर्तितं सन्ध्याकर्म समाप्य अन्ते अपि अग्निहोत्रं स्वयं हुनेत् पञ्चायतनपूजां च ततः कुर्यात् समाहितः शिवं गणपतिं सूर्यं विष्णुं तथा अर्चयेत् पौरुषेण तु सूक्तेन व्याकृत्या वा समाहितः मूलमन्त्रेण वा कुर्यात् ह्रीश्च ते इति मन्त्रतः भवानीं तु यजेत् मध्ये तथा ईशान्यां तु माधवम् आग्नेयां गिरिजानाथं गणेशं रक्षसां दिशि वायव्याम् अर्चयेत् सूर्यम् इति देवस्थितिक्रमः षोडशानुपचारांश्च षोडश ऋग्भिः हरेत् नरः देवीम् अभ्यर्च्य पुरतः यजेत् अन्यान् अनुक्रमात् न देवी पूजनात् पुण्यम् अधिकं क्वचित् ईक्ष्यते अत एव तु सन्ध्यासु सन्ध्यो उपास्तिः श्रुति ईरिता न अक्षतैः अर्चयेत् विष्णुं न तुलस्या गणेश्वरं दूर्वाभिः न अर्चयेत् दुर्गां केतकैः न महेश्वरं मल्लिकाजातिकुसुमं कुटजं पनसं तथा किंशुकं बकुलं कुन्दं लोद्रं तौ करवीरकं शिंशुपा अपराजिता पुष्पं बन्दूक अगस्त्यपुष्पके मदन्तं चिन्दुवारं च पालाशकुसुमं तदा दूर्वाङ्कुरं बिल्वदलं कुशमञ्जरिकां तथा शल्लकीमाधवी पुष्पम् अर्कमन्दारपुष्पकं केतकीं कर्णिकारं च कदम्बकुसुमं तथा पुन्नागः चम्पकः तद्वदूतिकात् तगरौ तथा एवमादीनि पुष्पाणि देवी प्रियकराणि च गुग्गुलस्य भवेत् धूपः दीपः स्यात् तैलतः कृत्वा इत्थं देवतापूजां ततो मूलमनुं जपेत् एवं पूजा समाप्य एव वेदाभ्यासं चरेत् बुधः ततः स्ववृत्त्या कुर्वीत पौष्यवर्गार्थसाधनं तृतीयदिनभागे तु नियमेन विचक्षणः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् 11 स्कन्धे सन्ध्यादिकृत्यवर्णनं नाम 17 सर्वं जगदम्बार्पणमस्तु। अथ 18 नारद उवाच पूजाविशेषं श्रीदेव्याः श्रोतुमिच्छामि मानद येन आश्रितेन मनुजः कृतकृत्यत्वम् आवहेत्। श्रीनारायण उवाच देवर्षे शृणु वक्ष्यामि श्रीमातुः पूजनक्रमं भुक्तिमुक्तिप्रदं साक्षात् समस्त आपत्निवारणम् आचम्यमौनि संकल्प्य भूतशुद्धि आदिकं चरेत्। मातृकान्यासपूर्वं तु षडङ्ग न्यासम् आचरेत्। शङ्खस्य स्थापनं कृत्वा सामान्य अर्घ्यं विधाय च पूजाद्रव्याणि च अस्त्रेण प्रोक्षयेत् मतिमान् नरः।
गुरोः अनुज्ञाम् आदाय ततः पूजां समारभेत् पीठपूजां पुरा कृत्वा देवीं ध्यायेत् ततः परम् आसनादि उपचारैश्च भक्तिप्रेमयुतः सदा स्नापयेत् परदेवीं तां पञ्चामृतरसादिभिः पौण्ड्र इक्षुरसपूर्णैः तु कलशैः शतसंख्यकैः स्नापयेत्यः महेशानीं न स भूयः अभिजायते यश्च रसैः एवं स्नापये जगदम्बिकां वेदपारायणं कृत्वा रसेन इच्छु उद्भवेन च वा तद्गेहं न त्यजेत् नित्यं रमा चैव सरस्वती यस्तु द्राक्षारसेन एव वेदपारायणं चरन् अभिषिञ्चेत् महेशानीं स कुटुम्बः नरोत्तमः रसरेणुप्रमाणं च देवी लोके महीयते कर्पूर अगरु काश्मीर कस्तूरी पङ्कपङ्किलैः सलिलैः स्नापये देवीं वेदपारायणं चरन् भस्मी भवन्ति पापानि शतजन्म अर्जितानि च यो दुग्धकलशैः देवीं स्नापयेद् वेदपाठतः आकल्पं स वसेत् नित्यं तस्मिन् वै क्षीरसागरे यस्तु दध्ना अभिषिच्येत्तां दधिकुल्या पतिः भवेत् मधुना च घृतेन एव तथा शर्करया अपि च स्नापयेत् कुल्यादि नदीनां स पतिः भवेत् सहस्रकलशैः देवीं स्नापयन् भक्तितत्परः इह लोके सुखी भूत्वा अपि अन्यलोके सुखी भवेत् क्षौमं वस्त्रद्वयं दत्त्वा वायुलोकं स गच्छति रत्ननिर्मितभूषाणां दाता निधिपतिः भवेत् काश्मीरचन्दनं दत्त्वा कस्तूरी बिन्दुभूषितं तथा सीमन्तसिन्दूरं चरणे अलक्तकपत्रकम् इन्द्रासने समारूढः भवेत् देवपतिः परः ताम्बूलं च ततो देवे कर्पूरशकल अन्वितं येलालवङ्गसंयुक्तं मुखसौगन्ध्यदायकं दद्यात् देव्यै महाभक्त्या येन देवी प्रसीदति मृदङ्गवीणा मुरज डक्का दुन्दुभिनिस्वनैः तोषये जगतां धात्रीं गायनैः अतिमोहनैः वेदपारायणैः स्तोत्रैः पुराणादिभिः अपि उत छत्रं च चामरे द्वे च दद्या देव्यै समाहितः राजोपचारान् श्रीदेव्यै नित्यमेव समर्पयेत् प्रदक्षिणां नमस्कारं कुर्यात् देव्याः अनेकदा क्षमापयेत् जगद्धात्रीं जगदम्बां मुहुर्मुहुः सकृत्स्मरणमात्रेण यत्र देवी प्रसीदति एतादृश उपचारैः च प्रसीदेत् अत्र कः स्मयः स्वभावतः भवेत् माता पुत्रे अति करुणावती तेन भक्तौ कृतायां तु वक्तव्यं किं ततः परम् अत्र ते कथयिष्यामि पुरा वृत्तं सनातनं बृहद्रथस्य दाजशेः प्रियं भक्तिप्रदायकं चक्रवाकः अभवत् पक्षी क्वचित् देशे हिमालये भ्रमन् नानाविधान् देशान् ययौ काशीपुरं प्रति अन्नपूर्णा महास्थाने प्रारब्धवशतः द्विजः जगामलीलया तत्र कणलोभात् अनाथवत् कृत्वा प्रदक्षिणाम् एकां जगाम स विहाय सां देशान्तरं विहाय एव पुरीं मुक्तिप्रदायिनीं कालान्तरे ममार असौ गतः स्वर्गपुरीं प्रति बुभुजे विषयान् सर्वान् दिव्यरूपधरः युवा कल्पद्वयं तथा भुक्त्वा पुनः प्राप भुवं प्रति क्षत्रियाणां कुले जन्म प्राप सर्वोत्तमोत्तमं बृहद्रथ इति नाम्ना अभूत् प्रसिद्धः शितिमण्डले महायज्वा धार्मिकश्च सत्यवादी जितेन्द्रियः त्रिकालज्ञः सार्वभौमः यमी परपरञ्जयः पूर्वजन्मस्मृतिः तस्य वर्तते दुर्लभा भुवि इति श्रुत्वा किंवदन्ति मुनयः समुपागताः कृत आतिथ्याः नृपेन्द्रेण विष्टरेषु ऊषुः एव ते पप्रच्छुः मुनयः सर्वे संशयो अस्ति महान् नृप केन पुण्यप्रभावेण पूर्वजन्मस्मृतिः तव त्रिकालज्ञानमेव अपि केन पुण्यप्रभावतः ज्ञानं तव इति तत् ज्ञातुम् आगताः स्म तव अन्तिकं वद निर्व्याजया वृत्त्या तदस्माकं यथा तथं श्रीनारायण उवाच इति तेषां वचः श्रुत्वा राजा परमधार्मिकः उवाच सकलं ब्रह्मन् त्रिकालज्ञानकारणं श्रूयतां मुनयः सर्वे मम ज्ञानस्य कारणं चक्रवाकः स्थितः पूर्वं नीचयोनिगतः अपि वा अज्ञानतः अपि कृतवान् अन्नपूर्णा प्रदक्षिणां तेन पुण्यप्रभावेण स्वर्गे कल्पद्वयस्थितिः त्रिकालज्ञानता अपि अस्मिन् अभूत् जन्मनि सुवृताः को वेद जगदम्बायाः
पदस्मृतिफलं कियत् स्मृत्वा तन्महिमानं तु पतन्ति अश्रूणि मे अनिशं दिगस्तु जन्म तेषां वै कृतघ्नानां तु पापिनां ये सर्वमातरं देवीं स्व उपास्यां न भजन्ति हि न शिव उपासना नित्या न विष्णु उपासना तथा नित्य उपास्तिः परा देव्याः नित्याश्रुत्या एव चोदिता किं मया बहु वक्तव्यं स्थाने संशयवर्जिते सेवनीयं पदाम्बोजं भगवत्याः निरन्तरं न अतः परतरं किञ्चित् अधिकं जगतीतले सेवनीया परादेवी निर्गुणा सगुणा अथवा श्रीनारायण उवाच इति तस्य वचः श्रुत्वा राजर्षेः धार्मिकस्य च प्रसन्नहृदया सर्वे गता स्वस्वनिकेतनम् एवं प्रभावा सा देवी तत्पूजायाः फलं कियत् अस्ति इति केन प्रष्टव्यं वक्तव्यं वा न केनचित् येषां तु जन्म साफल्यं तेषां श्रद्धा तु जायते येषां तु जन्म साङ्कर्यं तेषां श्रद्धा न जायते इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे देवी माहात्म्ये बृहद्रथकथानकं नाम अष्टादशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अत एकोनविंशोऽध्यायः श्रीनारायण उवाच अथ श्रूयतां ब्रह्मन् सन्ध्यां माध्याह्निकीं शुभां यद् अनुष्ठानतः अपूर्वं जायते अत्युत्तमं फलं सावित्रीं युवतीं श्वेतवर्णां चैव त्रिलोचनां वरदां च अक्षमालाढ्यां त्रिशूल अभयहस्तकां वृषारूढां यजुर्वेदसंहितां रुद्रदेवतां तमोगुणयुतां चैव भुवर्लोकव्यवस्थिताम् आदित्यमार्गसञ्चार कर्त्रीं मायां नमाम्यहम् आदिदेवीम् अथ ध्यात्वा आचमनादि च पूर्ववत् अथ च अर्घ्यप्रकरणं पुष्पाणि चिनुयात् ततः तद् अलाभे बिल्वपत्रं तोयेन मिश्रयेत् ततः ऊर्ध्वं च सूर्य अभिमुखं क्षिप्त्वा अर्घ्यं प्रतिपादयेत् प्रातः सन्ध्यादिवत् सर्वम् उपसंहारपूर्वकं मध्याह्ने केचित् इच्छन्ति सावित्रीं तु तद् इति रुचम् असम्प्रदायं तत्कर्म कार्यहानिः तु जायते कारणं सन्ध्ययोश्च अत्र मन्देः नाम राक्षसाः भक्षितुं सूर्यमिच्छन्ति कारणं श्रुतिचोदितम् अतस्तु कारणात् विप्रः सन्ध्यां कुर्यात् प्रयत्नतः सन्ध्ययोः उभयोः नित्यं गायत्र्या प्रणवेन च अम्बस्तु प्रक्षिपेतेन न अन्यथा श्रुतिघातकः आकृष्णेन इति मन्त्रेण पुष्पैः वा अम्बुविमिश्रितम् अलाभे बिल्वदूर्वादिपत्रेण उक्तेन पूर्वकम् अर्घ्यं दद्यात् प्रयत्नेन स अङ्गं सन्ध्याफलं लभेत् अत्रैव तर्पणं भक्ष्ये शृणु देवर्षि सत्तम भुवः पुनः पुरुषं तु तर्पयामि नमो नमः यजुर्वेदं तर्पयामि मण्डलं तर्पयामि च हिरण्यगर्भं च तथा अन्तरात्मानं तथैव च सावित्रीं च ततो देवमातरं सांकृतिं तथा सन्ध्यायां तथैव युवतीं रुद्राणि निमृजां तथा सर्वार्थानां सिद्धिकरीं सर्वमन्त्रार्थसिद्धिदां भूर्भुवः स्वः पुरुषं तु इति मध्याह्नतर्पणम् उदुथ्यम् इति सूक्तेन सूर्य उपस्थानमेव च चित्रं देवानाम् इति च सूर्योपस्थानमाचरेत् ततो प्रथम जपं प्रकुर्वीत मंत्रसाधन तत्परः जपस्य अपि प्रकारं तु वक्ष्यामि शृणु नारद कृत्वा उत्थानौ करौ प्रातः सायं च अधः करौ तथा मध्याह्ने हृदयस्थौ तु कृत्वा जपम् उदीरयेत् पूर्वद्वयम् अनामिक्याः क्रमेण तु तर्जनीमूलपर्यन्तं करमाला प्रकीर्तिता गोघ्नः पितृघ्नः मातृघ्नः भ्रूणः गुरुतल्पगः ब्रह्मस्व क्षेत्रहारी च यश्च विप्रः सुरां पिबेत् स गायत्र्याः सहस्रेण पूतः भवति मानवः मानसं वाचिकं पापं विषय इन्द्रियसङ्गजं तत्किल्बिषं नाशयति त्रीणि जन्मानि मानवः गायत्रीं यः न जानाति वृथा तस्य परिश्रमः पठे च चतुरः वेदान् गायत्रीं च एकतः जपेत् वेदानां च आवृत्तेः तद्वत् गायत्री जप उत्तमः इति मध्याह्नसन्ध्यायाः प्रकारः कीर्तितः मया अतः परं प्रवक्ष्यामि ब्रह्मयज्ञविधिक्रममिति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायाम् एकादशस्कन्धे मध्याह्नसन्ध्यावर्णनं नाम एकोनविंशोऽध्यायः
सर्वं जगदम्बार्पणमस्तु। अथ विंशोऽध्यायः। श्रीनारायण उवाच। त्रिः आचम्य द्विजः पूर्वं द्विमार्जनम् अथ आचरेत्। उपस्पृशेत् सव्यपाणिं पादौ च प्रोक्ष्येत्। ततः शिरसि चक्षुषि तथा नासायां श्रोत्रदेशके हृदये च तथा मौलौ प्रोक्षणं सम्यगाचरेत्। देशकालौ समुच्चार्य ब्रह्मयज्ञमत आचरेत्। द्वौ दर्भौ दक्षिणे हस्ते वामे त्रीन् आसने सकृत्। उपवीते शिखायां च पादमूले सकृत् विमुक्तये सर्वपापक्षयार्थं च एवमेव हि सूत्रोक्तदेवताप्रीत्यै ब्रह्मयज्ञं करोमि अहं। गायत्रीं त्रिः जपेत् पूर्वं च अग्निम् ईळे ततः परं यदङ्गे इति ततः प्रोच्य अग्निर्वै इति कीर्तयेत्। अथ महाव्रतं चैव पन्था एतच्च कीर्तयेत्। अथात संहितायाश्च विदा भगवत् इत्यपि महाव्रतस्य इति तथा ईशे त्वोर्जे इतीव हि अग्न आयाहि च इति एवं षण्णो देवी इति च। अथ तस्य सम् आम्नायः वृद्धिरादैश्च इतीव हि। अथ शिक्षां प्रवक्ष्यामि 5 संवत्सर इति च। मयरस तज बन इत्येव गोगर्मा इत्येव कीर्तयेत्। अथातो धर्मजिज्ञासा अथातो ब्रह्म इत्यपि तत्क्षम्यो इति च प्रोच्य ब्रह्मणे नमः इत्यपि तर्पणं चैव देवानां तथा कुर्यात् प्रदक्षिणं। प्रजापतिश्च ब्रह्मा च वेदा देवाः तथा ऋषयः सर्वाणि चैव छन्दांसि तथा ओङ्कारः तथैव च वषट्कारः व्याहृतयः सावित्री च ततः परं गायत्री च यज्ञाश्च द्यावा पृथ्वी इत्यपि अन्तरिक्षं तु अहोरात्राणि च साङ्ख्या अतः परं सिद्धा समुद्रा नद्यश्च गिरयश्च ततः परं क्षेत्र औषधि वनस्पत्यः गन्धर्व अप्सरसः तथा नागा वयांसि गावश्च साध्या विप्रास्तथैव च यच्च रक्षांसि भूतानि इत्येवम् अन्तानि कीर्तयेत्। अथो निवीति भूत्वा च ऋषीन् सन्तर्पयेदपि शतर्चिनः माध्यमाश्च गृत्समदः तथैव च विश्वामित्रः वामदेवः अत्रि भरद्वाज एव च वसिष्ठश्च प्रघातश्च पावमान्यस्ततः परं क्षुद्रसूक्ता महासूक्ताः सनकश्च सनन्दनः सनातनस्तथैव अत्र सनत्कुमार एव च कपिल आसुरी नामानौ ओहलिः पञ्चशीर्षकः प्राचीना वीतिना तच्च कर्तव्यम्। अथ तर्पणं सुमन्तो जैमिनी वैशम्पायनः पैल सूत्रयुक् भाष्य भारत पूर्वं च महाभारत इत्यपि धर्माचार्या इमे सर्वे तृप्यन्तु इति च कीर्तयेत्। जानन्ति बाहवी गार्ग्य गौतमाश्चैव शाकलः भाभ्रव्य माण्डव्य युतः माण्डूकेयः ततः परं गार्गी वाचक्नवी चैव वडवा प्रातिथेयिका सुलभा युक्त मैत्रेयी कहोलश्च ततः परं कौशीतकं महाकौशीतकं वै तर्पये। ततः भारद्वाजं च पैङ्ग्यं च महापैङ्ग्यं सुयज्ञकं साङ्ख्यायन मैतरेयं महैतरेयम् एव च बाष्कलं शाकलं चैव सुजातवक्त्रमेव च औदवाहिं च सौजामिं शौनकं च आश्वलायनं ये च अन्ये सर्वे आचार्याः ते सर्वे तृप्तिमाया आप्नुयुः। ये के अस्मत्कुले जाताः अपुत्र गोत्रिणः मृताः ते गृह्णन्तो मया दत्तं वस्त्रनिष्पीडन उदकम्। एवं च ब्रह्मयज्ञस्य विधिः उक्तः महामुने यश्च अयं कुरुते ब्रह्मयज्ञस्य विधिम् उत्तमम्
सर्ववेदाङ्गपाठस्य फलमाप्नोति साधकः वैश्वदेवं ततः कुर्यात् नित्यश्राद्धं तथैव च अतिथिभ्यः अन्नदानं च नित्यमेव समाचरेत् गोग्रासं च ततो दत्त्वा भुञ्जीत ब्राह्मणैः सह अन्हस्तो पञ्चमे भागे प्रकुर्यात् एतदुत्तमम् इतिहासपुराण आद्यैः षष्ठ-सप्तमकौ नयेत् अष्टमे लोकयात्रा तु बहिः सन्ध्यां ततः पुनः अतः सायन्तनीं सन्ध्यां प्रवक्ष्यामि महामुने यद् अनुष्ठानमात्रेण महामाया प्रसीदति आचम्य प्राणान् आयम्य साधकः स्थिरमानसः बद्धपद्मासनः योगी सायंकाले स्थिरो भवेत् श्रुतिस्मृति आदिकर्मादौ स गर्भः प्राणसंयमः अगर्भः ध्यानमात्रं तु स च अमन्त्रः प्रकीर्तितः भूतशुद्ध्यादिकं कृत्वा न अन्यथा कर्म कीर्तितं स लक्षो देवतां ध्यात्वा पूरकुम्भकरेचकैः ध्यानं प्रकुर्यात् सन्ध्यायां सायंकाले विचक्षणः वृद्धां सरस्वतीं देवीं कृष्णाङ्गीं कृष्णवाससं शङ्खचक्र गदा पद्म हस्तां गरुडवाहनां नानारत्नलसद्भूषां क्वणन्मञ्जीरमेखलाम् अनर्घ्यरत्नमुकुटां ताराहारावळीयुतां ताटङ्गबद्धमाणिक्य कान्तिशोभि कपोलकां पीताम्बरधरां देवीं सच्चिदानन्दरूपिणीं सामवेदेन सहितां संयुतां सत्त्ववर्त्मना व्यवस्थितां च स्वर्लोके आदित्यपथगामिनीम् आवाहयामि अहं देवीम् आयान्तीं सूर्यमण्डलात् एवं ध्यात्वा च तां देवीं सन्ध्या सङ्कल्पम् आचरेत् आपोहिष्ठ इति मन्त्रेण अग्निश्च इति तथैव च विदद्यात् आचमनकं शेषं पूर्ववत् ईरितं गायत्री मन्त्रमुच्चार्य श्रीनारायणप्रीतये अर्घ्यं दद्यात् च सूर्याय साधकः शुद्धमानसः उभौ पादौ समौ कृत्वा हस्ते धृत्वा जल अंजलिं देवं ध्यात्वा मण्डलस्थं चिपेद् अर्घ्यं ततक्रमात् अर्घ्यं दद्यात् यो नीरे मूढात्मा ज्ञानवर्जितः उल्लङ्घ्य स्मृति मन्त्रांश्च प्रायश्चित्ती भवेद् द्विजः ततः सूर्यम् उपस्थाय अपि असावादित्यमन्त्रतः गायत्र्याश्च जपं कुर्यात् उपविश्य ततो भृसीं सहस्रं वा तदर्धं वा श्रीदेवी ध्यानपूर्वकं यथा प्रातः पुनस्तद्वत् उपस्थानादिकं चरेत् सायं सन्ध्या तर्पणे च क्रमेण परिकीर्तयेत् वसिष्ठः ऋषिः एव अत्र सरस्वत्याः प्रकीर्तितः देवता विष्णुरूपा सा छन्दश्चैव सरस्वती सायंकालीनसन्ध्यायाः तर्पणे विनियोगकः स्वः इति उक्त्वा च पुरुषं सामवेदं तथैव च मण्डलं च इति सम्प्रोच्य कृष्ण हिरण्यगर्भकं तथैव परमात्मानं ततोपि च सरस्वतीं वेदमातरमेव अत्र संकृतिं तद्वदेव च संध्यां वृद्धां तथा विष्णुरूपिणीम् उषसीं तथा निर्मृजीं च तथा सर्वसिद्धीनां कारिणीं तथा सर्वमन्त्र अधिपतिकां भूर्भुवः स्वश्च पुरुषम् इत्येवं तर्पणं कार्यं सन्ध्यायाः श्रुतिसम्मतं सायं सन्ध्याविधानं च कथितं पापनाशनं सर्वदुःखकरं व्याधिनाशकं मोक्षदं तदा सदाचारेषु सन्ध्यायाः प्राधान्यं मुनिपुङ्गव सन्ध्या आचरणतः देवी भक्त अभीष्टं प्रयच्छति इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां एकादशस्कन्धे ब्रह्मयज्ञादिकीर्तनं नाम 20ोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।